श्री यतिराजाय विवेकानंद सूरये सच्चित्सुख स्वरूपाय स्वामिने नमः श्री शंकरानंद गुरुपादांबुजन्मने सविलास महामोह ग्राह ग्रासैक कर्मणे। गतदिने 28 श्लोकः समाप्तः। इदानीं 39 श्लोकसंख्या। तैजसा विश्वतां याताः देवतिर्यं नरादयः ते पराग्दर्शिनः प्रत्यक्तत्वबोधविवर्जिताः इत्यस्ति। विषयः एवमासीत्, प्राज्ञः तेजसो जातः सूक्ष्मशरीरोपाधिकः सन् स एव इदानीं स्थूलशरीरोपाधिकः सन् विश्वो भवति, हिरण्यगर्भश्च वैश्वानरो भवति इति उक्तम्। अग्रे तत्रैव वर्तमानाः तेजसाः विश्वाः भवन्ति। तेजसाः विश्वाः भवन्ति। ये पूर्वं सूक्ष्मशरीरे तेजसाः ते इदानीं स्थूलशरीरे विश्वाः। तेषाम् अवान्तरभेदमाह देव तिर्यगिति। इदानीं तेषां विश्वसंज्ञां प्राप्तानां जीवानां तत्त्वज्ञानरहितत्वेन संसारापत्तिप्रकारं सदृष्टान्तं श्लोकद्वयेनाह ते परागिति। ये जीवाः स्थूलशरीरमपि प्राप्तवन्तः, स्थूलशरीरं प्राप्य ततः किं कुर्वन्ति? कर्मवशात् स्थूलं शरीरं नवं आयाति। एकस्मिन् स्थूलशरीरे पतिते सत्यपि पुनः अन्यत् स्थूलशरीरम् उत्पद्यते। किमर्थम् एवं भवति? पुनः पुनः नूतनं शरीरं ते किमर्थं स्वीकुर्वन्ति इत्यत्र सदृष्टान्तम् आह श्लोकद्वयेन तत्त्वज्ञानरहितत्वेन संसारापत्तिप्रकारं। कारणम् इदमेव, तत्त्वज्ञानराहित्यं। यावत् तत्त्वज्ञानं नोत्पद्यते तावत् जीवाः अवश्यं संसरन्ति। अतः इमम् अर्थं श्लोकद्वयेन वदति ग्रन्थकारः। ते पराग्दर्शिनः। ते इत्युक्तौ ये विश्वाः जीवाः देवादयः पराग्दर्शिनः। पराग् इत्यस्य बाह्यं, प्रत्यक् अन्तः पराग् बाह्यं। ते बाह्यानेव शब्दादीन् पश्यन्ति न तु प्रत्यगात्मानं। प्रत्यगात्मानं ते न पश्यन्ति। ते जीवाः संसारिणः प्रायः बहिरेव पश्यन्ति। अर्थात् अन्तः विद्यमानम् आत्मानं प्रत्यगात्मानं ते न जानन्ति। तत्र बहूनां तं प्रत्यगात्मानं द्रष्टुम् इच्छापि न जायते। प्रायः सर्वेपि बाह्यान् विषयान् एव इच्छन्ति, तदेव पश्यन्ति। अतः ते पराग्दर्शिनः इत्युक्तम्। ते पराग्दर्शिनः प्रत्यक्तत्वबोधविवर्जिताः। यदि कदाचित् तैः प्रयत्नः कृतः स्यात् तर्हि प्रत्यक्तत्वं विज्ञातं स्यात्, किन्तु ते तदर्थं नैव प्रयतन्ते बहवः पराग्दर्शिनः। तथापि कश्चित् तु भवति महात्मा यः प्रत्यगात्मानमपि पश्यति। कठोपनिषदः इदं वाक्यम् अवश्यं स्मर्तव्यं। तत्र पराञ्चिखानि व्यतृणत् स्वयं भूः तस्मात् परां पश्यति नान्तरात्मन् इत्युक्तम्। अयमेव अर्थः। ईश्वरेण सृष्टिरेव तथा कृता वर्तते, यथा इन्द्रियाणि बहिरेव गच्छन्ति।
अतः बहिर्गच्छताम् इन्द्रियाणाम् अनुसरणं कुर्वन्तः जीवाः बाह्यान् विषयान् पश्यन्ति। बहवः एवमेव भवन्ति, तथापि कश्चित् धीरः प्रत्यगात्मानमैक्षत। कश्चित् तु धीरः भवति, विवेकी, सः प्रत्यगात्मानं पश्यति। अतः ग्रन्थेपि ते पराग्दर्शिनः प्रत्यक्तत्वबोधविवर्जिताः इत्युक्तम्। बाह्यानेव शब्दादीन् पश्यन्ति, न तु प्रत्यगात्मानं। तदेव अत्र पराञ्चिखानि वितरणत् स्वयंभूः तस्मात् परां पश्यति नान्तरात्मन् इति श्रुतेः काटकश्रुतिः। ननु तार्किकादयः देहव्यतिरिक्तमात्मानं जानन्ति इत्याशङ्क्य। तत्र प्रश्नः, तार्किकाः सन्ति खलु, तार्किकाः अन्ये साङ्ख्या वा मीमांसका वा, ते आत्मानं जानन्ति खलु, तेषाम् आत्मज्ञानं नैव वर्तते इति न, ते केवल अत्यन्तं पामराः न भवन्ति इति चेत् तदा वदति ते जानन्ति, तथापि श्रुतिसिद्धं तत्त्वं न जानन्ति। कथञ्चित् आत्मानं जानन्ति, युक्त्या ते साधयन्ति। अतः शरीरे प्रवृत्तिर्जायते, आत्मानं विना शरीरे प्रवृत्तिर्न भवति, अतः अत्र शरीरे कश्चित् आत्मा भवेदेव इत्येवं ते जानन्ति, देहाद् व्यतिरिक्ततया जानन्ति। किन्तु अखण्ड सच्चिदानन्द ब्रह्मस्वरूपोऽयमात्मा इति यः अर्थः श्रुत्या उपदिश्यते तन् न जानन्ति इति इत्याह प्रत्यगिति। अग्रे कुर्वते कर्म भोगाय कर्म कर्तुञ्च भुञ्जते नद्यां कीटा इवावर्तात् आवर्तान्तरमाशु च। आशुते कुर्वते इति अत एव भोगाय सुखदुःखाद्यनुभवाय मनुष्यादि शरीराण्यधिष्ठाय कर्म तत्तच्छरीरोचितानि कर्माणि कुर्वते। कर्म कुर्वते, कर्म कुर्वन्ति इत्यर्थः। ते जीवाः न हि कश्चित् क्षणमपि जातितिष्ठत्य कर्म कृत् इति गीतायां। यत्किञ्चित् कर्म अवश्यं कुर्वन्ति। किमर्थं कर्म कुर्वन्ति? भोगाय। भोगो नाम यद्यपि सुखं वा दुःखं वा उभयोरप्यनुभवः, तथापि दुःखं केनापि नेष्यते। दुःखमेव प्राप्यते तदन्यत्, किन्तु दुःखम् इच्छाविषयो न भवति। अतः ते भोगाय सुखप्राप्ति इच्छया सुखसाधने वा दुःखसाधने वा यत्किञ्चित् कुर्वन्ति। तदुच्यते व्याख्याने सुखदुःखाद्यनुभवाय मनुष्यादिशरीराण्यधिष्ठाय कर्म कुर्वन्ति तत्तच्छरीरोचितानि कर्माणि कुर्वन्ति। जातौ एकवचनं, कर्म इत्युक्तौ एकमेव कर्म कुर्वन्ति इति न, कर्मत्वजातिरेका इत्यभिप्रायेण एकवचनं प्रयुक्तं। बहूनि कर्माणि कुर्वन्त्येव। पुनश्च कर्म कर्तुं देवादिशरीरैस्तत्तत् फलं भुञ्जते च। देवादिशरीरं, देवो भूत्वा मनुष्यो भूत्वा अथवा अन्यत् शरीरं स्वीकृत्य तत्तत् कर्म फलम् अनुभवन्ति। कुतः इति चेत् पुनस्तत्र कर्म कुर्वन्ति। प्राकृत कर्म फलरूपेण इदानीं ते शरीरं प्राप्तवन्तः, इदानीं पुनः कर्म कुर्वन्तः सन्ति। पुनः इदानीं यत् कर्म कुर्वन्ति एतेषां कर्मणां फलरूपेण पुनरेव अग्रे अन्यत् शरीरं प्राप्स्यन्ति। महोदय, मम एकं भिन्नं प्रश्नं वर्तते। यत् उच्यते यत् यथा कर्म तथैव शरीरं भवति परस्मिन् जन्मनि, तत्र नरादीनां शरीरं तु भवति, परन्तु तत्रापि भेदो भवति, नाम पुरुषस्त्री शरीरभेदः। तत्र भिन्नं भिन्नं कार्यं सिद्ध्यति। तस्मात् किं पुरुषशरीरलाभाय भिन्नं कर्मफलम् अपेक्षितं नारीशरीरं नाम तत् प्रापणे अन्यद्विधं तत् कार्यं कारणम् इति भवति वा? एवं वर्तते। वयं यद्यपि समाजे स्त्री पुरुषः सर्वे समानाः इति वदामः, व्यवहारार्थं व्यवहारकाले तथैव भवति, तथापि शास्त्रदृष्ट्या यदा विचारयामः, पुरुषजन्म पुण्यस्य आधिक्ये सति कृतकर्मणाम्। एवं तत्रापि क्रमः अस्ति। अत्यन्तं पुण्यकर्मणां बाहुल्यमस्ति तर्हि देवशरीरं प्राप्नोति,
अनन्तरं पापकर्मणामेव आधिक्ये अत्यन्तम् अधमां योनिं प्राप्नोति। यदि पुण्यपापयोः मध्यमभावः तदा मनुष्यजन्म प्राप्नोति इति स्थितिः। तत्रापि पुनः मनुष्यजन्मापादककर्मस्वपि पुनः तारतम्यं वर्तते। अतः मनुष्येष्वपि महान् भेदः भवति। तत्तज्जातिषु स्त्री पुरुषः धनी निर्धनः एवं सर्वाङ्गोपेतः अथवा केनचिदङ्गेन विकलः अथवा केनापि रोगेण ग्रस्तः निरोगः इत्येवं महान् भेदः भवति। तत्र मया इदमेव शरीरं प्राप्तव्यम् इति अनेन कर्त्रा पुरुषेण इच्छा क्रियते तथैव भवति इति न। उत्तमं जन्म भवतु अथवा पुरुषशरीरस्य प्राप्तिर्भवतु इति इच्छया सह कर्म कुर्यात्, किन्तु कर्म करोति चेत् तत् कदा फलं प्राप्नोति तत्तु अस्माकम् अधीने नास्ति। कृतस्य कर्मणः फलं तु अवश्यम् अनुभूयते एव, किन्तु कदा इति समयस्य सीमानं निर्धारयितुं वयं न शक्नुमः। अतः कदाचित् पुरुषः भवेत्, कदाचित् स्त्री भवेत्। यद्यपि इच्छा जाता आसीत् पुरुषजन्म एव प्राप्तव्यमिति इच्छा तस्य अभूत् यद्यपि, तथापि इच्छामात्रेण किमपि न सिद्ध्यति। कर्म कर्तव्यं, तत्रापि साङ्गं कर्म, कर्मस्वपि महान् परिश्रमः वर्तते। ईषदपि अल्पेनापि दोषेण रहितं कर्म क्रियते केनचित् इति वक्तुं न शक्यते। अज्ञानाद्वा प्रमादाद्वा दोषः भवति। अतः कृतकर्मस्वपि जीवेषु पुनर्भेदो भवत्येव। एवञ्च इच्छा तु भवितुमर्हति एतादृशमेव जन्म मम भवेदिति, किन्तु तथैव भवति सर्वात्मना इति वक्तुं न शक्यते। यतः परमेश्वरः कर्मफलदाता वर्तते, सः अनेन अनुष्ठितस्य कर्मणः स्वरूपं दृष्ट्वा फलं ददाति। तदपि इदानीमेव ददाति, अग्रिमजन्मैव तथा भवति इति नियन्तुं न शक्यते। महोदय न तदस्ति, अहं वदामि यत् पुरुषजन्म प्रापणे तत्र किमपि पुण्यम् अधिकं क्रियते चेत् पुरुषजन्म प्राप्यते, नारीजन्म च किञ्चित् न्यूनं भवति चेत् तथा भवति, एवम् अस्ति वा? तथा अस्ति। उक्तं खलु मया, पुरुषे नाम मनुष्येष्वेव महत् तारतम्यं वर्तते। तत्र केनचित् कारणेन तत् नाम कृतकर्मणाम् अनुसारेणैव एतद् भवति। अतः यदि एवं कुर्मः, मनुष्यजन्म ये प्राप्नुवन्ति तत्र विभागद्वयं कुर्मः। अत्यन्तं पुण्यकर्मणां बाहुल्यमस्ति, तत्र बाहुल्ये काचित् न्यूनतापि वर्तते। ईषत् न्यूनता वर्तते चेत् स्त्रीजन्म, उत्कर्षे सति पुरुषजन्म इति तथा क्रमः। जन्तूनां नरजन्म दुर्लभम् अतः पुंस्त्वम् इत्युच्यते। अतः तत्र ईषत् पुण्यकर्मणाम् आधिक्ये पुरुषः, किञ्चित् न्यूनतायां स्त्रीजन्म। अग्रे गच्छामः। महोदय, मम एकः प्रश्नः अस्ति। तत्र कदाचित् मया श्रुतं यत् कोऽपि जनः मृत्युकाले यत् जन्म इच्छति तत् जन्म एव प्राप्यते तेन परस्मिन् जन्मनि, एवं सत्यं वा? अत्र ज्ञातव्याः विषयाः बहवः सन्ति। प्रथमतः एवमुच्यते, मरणकाले यं भावं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तन्तमेवेति कौन्तेय इति। किन्तु तत्र एकं विशेषणम् अन्ते वर्तते, सदा तद्भावभावितः। कश्चन मरणपर्यन्तमपि सर्वम् अकार्यं कृत्वा दुष्कृतमेव कृत्वा अन्ते उत्तमं स्मरति, किञ्चित् शरीरम् अग्रे प्राप्तव्यं तत् स्मरति, तेन उत्तमं जन्म प्राप्नोति इति न। यतः मरणकाले तु यदा जीवः म्रियते तस्य अधीने किमपि न भवति, सर्वं पराधीनं। तर्हि मरणकाले किं स्मृतिपथे आयाति? अयं तु इदानीं स्वतन्त्रो नास्ति इति चेत् आजन्म आमरणं तेन यत् कर्म कृतम् अथवा यः भावः चिन्तितः स एव पुनरायाति प्रयत्नं विनापि।
सः प्रयत्नपूर्वकं तत् स्मरति इति न, प्रयत्नः कर्तुमेव न शक्यते। तर्हि कथम् आयाति स्मृतिः? तेन तावत् पर्यन्तं मरणपर्यन्तं यः भावः चिन्तितः स एव मरणकालेऽप्यायाति, तद्बलात् सः पुनः जन्मान्तरं प्राप्नोति। मम अभिप्रायः अवगतः इति मन्ये। अन्ते यः भावः स्मृतः स एव कारणम् इति न, अन्ते सः भावः कथम् आगतः। उदाहरणार्थम् इदानीं नोटिस् बोर्ड् मध्ये अस्य अधिकाः अङ्काः इति यदि नोटिस् वर्तते, तर्हि नोटिस् बोर्ड् मध्ये तस्य अधिकाः अङ्काः इति कारणेन सः उद्योगं प्राप्नोति इति न। किमर्थं नोटिस् बोर्ड् मध्ये अधिकाः अङ्काः आगताः इत्युक्तौ तदा तावान् परिश्रमः पूर्वं तेन कृतः अस्ति, अतः परीक्षा सम्यक् जाता, उत्तमाः अङ्काः आगताः। तद्वदत्रापि आं महोदय, आमामाम् अवगतं महोदय। अस्तु, अग्रे गच्छामः। कुर्वते कर्मभोगाय कर्म कर्तुं च भुञ्जते इति जातम्। अत्र दृष्टान्तः उच्यते, पुनः पुनः जन्म कर्म इति इदं संसरणम् अथवा संसारः कथं भवति इत्यत्र दृष्टान्तः व्याख्याने भुञ्जते च फल अनुभवाभावे तत्तत् सजातीय इच्छा अनुपपत्त्या तत्तत् साधनानुष्ठान अनुपपत्तेः। कुर्वते कर्म भोगाय इति जातं, कर्म कर्तुं च भुञ्जते इति वर्तते। तस्य तात्पर्यम् इदं भवति, भोगार्थं कर्म, कर्मार्थं भोगः। कर्मार्थं भोगः इत्यस्य अयमर्थः, भोगः कर्म प्रति कारणं। कथं कारणं भवति इति चेत्, पूर्वं तत् सजातीयं तेन कर्त्रा अनुभूतम्, अतः तदेव फलम् इच्छन् सः तदेव तत् सजातीयं कर्म करोति। यथा लौकिकम् उदाहरणं, भोजनं किमर्थं कुर्मः इति चेत्, भोजने कृते सति तृप्तिर्जायते इति पूर्वम् अस्माकम् अनुभवः वर्तते, संस्काररूपेण तदस्माकं बुद्धौ अस्ति, अतः पुनरिदानीं भोजनं कुर्मः। एवमेव लौकिकं वा शास्त्रीयं वा यद्यत् कर्म, तत् कर्मफलं कदा इति वक्तुं न शक्यते, जन्मान्तरे पूर्वस्मिन् ततोपि पूर्वस्मिन् यदा कदापि तत् कर्मफलं तेन अनुभूतं, तज्जन्यसंस्कारवशात् तदेव फलं प्राप्तुम् इदानीं तत् सजातीयं कर्म करोति। यदि कर्मफलं तेन नानुभूतं तर्हि तत् फलं प्राप्तुम् इच्छा एव न जायेत। इच्छा जायते कुतः? संस्कारवशात्। संस्कारः कथं जातः? पूर्वं यः कर्मफलभोगः आसीत् तेन, तस्मात् कर्म कर्तुं च भुञ्जते। यदि तादृशी इच्छा अर्थात् पूर्वकृत कर्म फलानुसारेण भोगः यदि तेन न अनुभूतः तर्हि इच्छा न जायते। इमम् अर्थं वर्णयति, तत् सजातीय फलानुभव अभावे तत्तत् सजातीय इच्छा अनुपपत्त्या इच्छा न जायते, तत्सत् साधनानुष्ठान अनुपपत्तेः, तदा तत् फलं प्राप्तुं साधनं सह नानुतिष्ठति। अतः पूर्वम् अनुभूतः भोगः अपि इदानीन्तन कर्मानुष्ठाने कारणम्। एवं वर्तमानाः ते जीवाः नदीप्रवाह पतिताः कीटाश्च आवर्तादावर्तान्तरमाशु व्रजन्तः यथा निर्वृत्तिं सुखं न लभन्ते। दृष्टान्तः उच्यते, एवं निरन्तरं जन्म कर्म एतदुभयं प्राप्नुवन्तः जीवाः कदापि एतस्मान् जन्म कर्म परम्परातः निर्मुक्ताः न भवन्ति, तत्रैव सञ्चरन्ति पुनः पुनः। तत्र दृष्टान्तः उच्यते, यथा नद्याः प्रवाहे पतिताः कीटाः, तत्र नद्यां ये आवर्ताः भवन्ति, भवद्भिः दृष्टं स्यात्, तत्रैव कीटाः इतस्ततः पुनः पुनः सञ्चरन्ति। किमर्थं सञ्चरन्ति इत्युक्तौ, ते कथञ्चित् तत्र पतिताः सन्ति, बहिः उपरि
आत्मानम् उद्धृत्य उपर्यागन्तुं न शक्नुवन्ति। अतः तत्रैव मूढाः सन्तः आत्मोद्धारण उपायं न जानन्तः अगत्या तत्रैव सञ्चरन्ति। जीवाः अपि तथैव पुनः पुनः जननमरण परम्परां निवर्तयितुम् उपायं न जानन्तः अथवा ज्ञात्वापि इच्छायाः अनुदयात् अथवा इच्छायां सत्यामपि तदर्थं साधनानुष्ठानम् अकुर्वन्तः तत्रैव संसरन्ति। अतः यथा कीटाः निर्वृतिं तत्र प्रवाहे पतिताः न लभन्ते एवं जीवाः अपि व्रजन्तो जन्मनो जन्म जन्मनः पुनर्जन्म जन्मनः पुनर्जन्म इत्युक्तौ मध्ये मरणं तु अस्त्येव व्रजन्तः सुखं नैव लभन्ते। अग्रे सत्कर्म परिपाकात्ते करुणानिधिनोद्धृताः प्राप्य तीरतरुच्छायां विश्राम्यन्ति यथा सुखम्। अनन्तरं तर्हि का गतिः? यदि निर्वृत्तिः सुखं प्राप्तव्यं चेत् किं कर्तव्यं, कदा प्राप्नुवन्ति इति चेत् व्याख्यानकारः वदन्ति एवं संसारापत्तिमभिधाय तन्निवृत्त्युपायं दर्शयितुं दृष्टान्तं तावदाह सत्कर्मेति। दृष्टान्ते तत्र प्रवाहे पतिताः कीटाः कथम् उद्धृताः भवन्ति इति विचार्यमाणे सत्कर्म परिपाकात् पूर्वोपार्जित पुण्यकर्म परिपाकात् कृपालुना केनचित् पुरुषविशेषेण उद्धृताः। केनापि पूर्वकृत पुण्यवशात् केनापि पूर्वकृतेन पुण्येन ते यः कोऽपि जीवः सः कीटो वा भवतु अथवा मनुष्यो वा यः कोऽपि सः प्राप्तात् दुःखात् निवृत्तो भवति। रक्षन्ति पुण्यानि पुराकृतानि इति वर्तते। वने रणे शत्रुजलाग्निमध्ये महारणमे पर्वतमस्तके वा सुप्तं प्रमत्तं विषमे स्थितं वा रक्षन्ति पुण्यानि पुराकृतानि। अतः ते कीटं कश्चन वयमपि तथा कुर्मः अथवा पश्यामः। कश्चन कीटः जले पतितः वर्तते, तत्र दुःखम् अनुभवति। कदाचित् वयं तं कीटं तस्मात् जलात् उद्धृत्य भूमौ स्थापयामः यथा। एवञ्च केनचित् पुरुषविशेषेण ते उद्धृताः कीटाः नदीप्रवाहात् बहिर्निस्सारिताः निस्सारिताः सन्तः तीरतरुच्छायां प्राप्य तीरे विद्यमानस्य तरोः छायां प्राप्य लब्ध्वा अग्रे प्राप्य तीरतरुच्छायां विश्राम्यन्ति यथा सुखं। सुखं यथा स्यात् तथा विश्राम्यन्ति। यतः बहुकालं तत्र नद्यां पतित्वा ते चलितुमपि असमर्थाः सञ्जाताः। अतः तत्र करुणानिधेः पुरुषस्य कारणात् ते उद्धृताः जाताः। एवमेव इदानीं दार्ष्टान्तिके योजयति उपदेशमवाप्यैवम् आचार्यात् तत्त्वदर्शिनः पंचकोशविवेकेन लभन्ते निर्वृत्तिं पराम्। इदानीं दृष्टान्तसिद्धम् अर्थं दार्ष्टान्तिके योजयति उपदेशमिति। एवम् उक्तेन प्रकारेण पूर्वोपार्जित पुण्यकर्म परिपाकवशादेव इत्यर्थः। अत्रापि यः संसरति जीवः सः संसारात् यदि मुक्तो भवति तर्हि तादृश मुक्तेः प्राप्तौ वा मोक्षेच्छायां जायमानायां वा पूर्वकृत पुण्यकर्म इव कारणं भवति। अन्यथा तत्र इच्छापि न जायते अथवा इच्छायां सत्यामपि केनापि उपदेशादिकं न क्रियते। अतः पूर्वकृत पुण्यकर्म परिपाकवशात् तत्त्वदर्शिनः तत्त्वदर्शिनः इति पंचमी तत्त्वदर्शिनः आचार्यात् प्रत्यगभिन्न ब्रह्मसाक्षात्कारवतः। सः आचार्यः कथं वर्तते इति चेत् सः स्वयं सम्प्राप्त तत्त्वदर्शनः। यथोच्यते वेदान्तसारे अर्थतोऽप्यद्वयानन्दात् अतीतद्वैतभारत। तथा तादृशम् आचार्यं लब्ध्वा तस्य सकाशात् आचार्यात् गुरोः सकाशात् उपदेशं
तत्त्वमस्यादि वाक्यार्थ ज्ञान साधनम किम उपदिशति आचार्यः इत्युक्तौ तत्त्वमस्यादि वाक्यम् उपदिशति अनन्तरं मनन निदिध्यासनाद्यनुष्ठानेन सः ज्ञानं प्राप्नोति शिष्यः वाक्यार्थ ज्ञान साधनं श्रवणं श्रवणं किम् इत्युक्तौ स्वयम् अग्रे वक्ष्यति वक्ष्यमाणम् अवाप्य सम्पाद्य पञ्चकोशविवेकेन ज्ञानं प्राप्नोति इत्युक्तं तत्र कस्य ज्ञानं ज्ञानं नाम आत्मज्ञानम् आत्मा कः सच्चिदानन्दस्वरूपः स इदानीमेव वर्तते खलु सर्वैः ज्ञायते एव अहम् अहम् इति सर्वोऽपि आत्मानं जानाति इति चेत् पूर्वम् उक्तं कथं ज्ञायते इत्युक्तौ अध्येतृवर्गमध्यस्थ पुत्राध्ययनशब्दवत् देह मन इन्द्रियाद्युपाधिकत्वेन ज्ञायते विविक्ततया तु न ज्ञायते तर्हि कैः सह तस्य अविवेको जातः के इमम् आत्मानम् आवृण्वन्ति अथवा आच्छादयन्ति इति चेत् पञ्चकोशाः सन्ति तैरावृतः वर्तते तेषाम् अपगमे सः आत्मानं याथार्थ्येन जानाति अतः इमम् अर्थं वक्तुम् अवतरणिकां करोति ग्रन्थकारः पञ्चकोशविवेकेन पञ्चकोशाः अग्रे वक्ष्यन्ते अन्नादीनां पञ्चानां कोशानां विवेकेन वक्ष्यमाण विवेचनेन विवेकः विवेचनं पृथक्करणम् इति यावत् कथं पृथक्करणम् इति चेत् अनात्मसमुदाये पतितम् आत्मानं पूर्वमुक्तं खलु मुञ्जात् इषीकामिव इति अनात्मसमुदाये पतितम् आत्मानं तेभ्यः अनात्मभ्यः पृथक्कृत्य स्वस्वरूपेण केवलेन स्वस्वरूपेण आत्मा ज्ञातव्यः इत्यर्थः परां तदा किं भवति परां निर्वृतिं मोक्षसुखं लभन्ते प्राप्नुवन्ति ततः परं केते अन्नादयः पञ्चकोशाः इत्याकाङ्क्षायां तान् उपदिशति मूले अन्नं प्राणो मनो बुद्धिः आनन्दश्चेति पञ्चते कोशाः तैरावृतः स्वात्मा विस्मृत्य संसृतिं वर्जेत् मया पूर्वमुक्तमेतत् यत्र एवं रीत्या लिङ् प्रयोग इव श्रूयते व्रजेत् गच्छेत् स्यात् इति तत्र सर्वत्रापि छन्दसः आनुगुण्येन तथा प्रयोगः कृतः किन्तु विवक्षितः अर्थः संसृतिं व्रजेत् इत्युक्तौ संसृतिं व्रजति गच्छति अर्थं पश्यामः अन्नं प्राण इति अन्नं प्राणः मनः बुद्धिः आनन्दश्चेति पञ्चकोशाः तैत्तिरीयोपनिषदि उक्ताः ते पञ्चकोशाः अन्नं प्राणः मनः बुद्धिः आनन्दः इदमेव अग्रे ग्रन्थकारः दर्शयति अन्नमयः प्राणमयः मनोमयः बुद्धिः विज्ञानमयः आनन्दमयः इति शब्दान्तरेणापि उच्यते तत्र कारणं किमिति ग्रन्थकारः एव वदति एवं एते कोशाः तेषाम् अन्नादीनां कोशशब्दादिधेयत्वे कारणमाह तैरिति मूले तैरावृतः कोशाः इति किमर्थमुच्यन्ते इति चेत् कोशाः वस्तु आच्छादयन्ति एतैरपि अन्नादिभिरपि आत्मा आवृतो भवति आच्छादितो भवति तस्मात् आवरणं कुर्वन्ति इति आवारकत्वगुणयोगेन अयम् एते पञ्चकोशाः इत्युच्यन्ते तत् व्याख्यानकारः वर्णयति तैः कोशैः आवृतः आच्छादितः स्वात्मा स्वरूपभूतः आत्मा विस्मृत्य स्वस्वरूपविस्मरणेन संसृतिं व्रजेत् जननादिप्राप्तिरूपं संसारं व्रजेत् यदा कोशैः अयम् आच्छादितः जीवः तदा स्वस्वरूपं नैव जानाति यद्यपि स्वस्वरूपं तथैव वर्तते तथापि तत्र कश्चन दृष्टान्तः दीयते खलु व्याधकुले संवर्धित राजकुमारवत् कश्चन राजकुमारः बाल्यकाले एव स्वपरिवाराद् विसृष्टः अरण्ये संवर्धितः आत्मानं राजपुत्र इति नैव जानाति कदाचित् केनचित् कारुणिकेन पुरुषेण पूर्ववृत्तान्तं सर्वं स्मारयित्वा सः उपदिश्यते त्वं राजकुमारः असि तद्वत्
जीवः आत्मानं कर्ता भोक्ता इत्येवं मन्यमानः पुनः पुनः कर्म कुर्वन् भोगञ्च अनुभवन् पुनरेव कर्म कुर्वन् पुनर्भोगम् अनुभवन् संसरन् वर्तते। व्रजेत् स्पष्टं कोशो यथा कोशकार कृमेः आवरकत्वेन क्लेशहेतुः एवं अन्नादयोपि अद्वयानन्दाद्यावरकत्वेन आत्मनः क्लेशहेतुत्वात् कोशाः इत्युच्यन्ते। तत्र कश्चन कोशकारः कृमि भवति, तत्र तस्य आवरणेनैव वस्त्रादीनां निर्माणं क्रियते। सः कोशः केन कृतः इति चेत् कश्चन आगत्य तं कीटम् अथवा तं कृमिं कोशेन बध्नाति, स्वयमेव सः तादृशं कोशं निर्माय स्वात्मानं बध्नाति। तद्वत् अयं संसारः जीवस्य केन कृतः इति चेत् न सुखस्य दुःखस्य न कोऽपि दाता इत्यारभ्य अन्ते उच्यते स्वकर्मसूत्रग्रथितो हि लोकः। एवञ्च कोशेन कोशः यथा यम् आच्छादयति तस्य क्लेशहेतुर्भवति, एवम् अन्नादयोपि अद्वय आनन्दत्वाद्यावरकत्वेन आत्मानम् आवृण्वन्ति। सर्वात्मना आवृण्वन्ति इति न, केनचिद्रूपेण आत्मप्रतीतिः वर्तते एव, तथापि सच्चिदानन्दस्वरूपत्वेन आत्मनः भानं नास्ति, भानेऽप्यभानम् इति पूर्वमुक्तम्। एवं ते आच्छाद्य आत्मनः क्लेशहेतुत्वात् कोशाः इत्युच्यन्ते इत्यर्थः। अग्रे स्यात् पञ्चीकृतभूतोत्थो देहः स्थूलोन्न संज्ञकः लिङ्गे तु राजसैः प्राणैः प्राणः कर्मेन्द्रियैः सह संक्षेपेण कोशानां स्वरूपं दर्शयति। व्याख्याने महोदय कोशानाम् अपि च सूक्ष्मशरीराणां कोऽपि सम्बन्धः अस्ति वा? अस्ति, सम्यक् पृष्टं। तत्र पञ्चकोशाः त्रीणि शरीराणि। पञ्चकोशानां मध्ये योऽयम् अन्नम् अथवा अन्नमयः इत्युच्यते, सः स्थूलशरीरम्। अनन्तरं प्राणमय मनोमय विज्ञानमयकोशाः त्रयः, ते सूक्ष्मशरीरे अन्तर्भवन्ति। आनन्दमयकोशः स एव कारणशरीरम्। एवञ्च स्थूलशरीरे एवं कारणशरीरे च एकैक एव कोशः, सूक्ष्मशरीरे तावत् इतरे अवशिष्टाः त्रयः कोशाः भवन्ति। अग्रे तेषां कोशानां स्वरूपाणि क्रमेण व्युत्पादयति स्यात् पञ्चीकृतभूतोत्थः इति। स्यात् पञ्चीकृते इत्यादिना मोदादिवृत्तिभिः इत्यन्तेन सार्धश्लोकद्वयेन पञ्चकोशाः निरूप्यन्ते। यद्यपि विस्तरः वर्तते एव, अग्रे पञ्चकोशविवेकः इति प्रकरणं वर्तते, इदानीं प्रसङ्गप्राप्तं स्मृतस्य उपेक्षा अनर्हत्वमिति रीत्या संक्षेपेण वदति सार्धश्लोकद्वयेन। स्यात् पञ्चीकृतभूतोत्थः, पञ्चीकृतेभ्यः भूतेभ्यः उत्पन्नः अयं स्थूलदेहः अन्नसंज्ञकः, अन्नमयशब्दितः। अन्नादेव जायते, अन्नादेव, यतः भुक्तम् अन्नमेव रसादिरूपेण परिणतं भूत्वा पुनरग्रे स्त्रीशरीरं प्राप्य नूतनस्य जीवस्य उत्पत्तये कारणं भवति। अतः सर्वे अन्नाद्येव खल्विवानि भूतानि जायन्ते इति तैत्तिरीयश्रुतिः। सः अन्नम् इति वा अन्नमयः इति वा प्रथमः कोशः। यदिदं स्थूलशरीरमिति इदानीम् उक्तम्, इदं दृश्यमानं स्थूलशरीरमेव अन्नमयकोशः। कोशः स्यात्। प्राणस्तु, प्राणः अथवा प्राणमयः कोशः कः इति चेत् लिङ्गशरीरे वर्तमानैः राजसैः रजोगुणकार्यभूतैः प्राणैः प्राणापानादिभिर्वायुभिः पञ्चभिः वागादिभिः कर्मेन्द्रियैः सह दशभिः स्यात्।
मूले लिंगे तु राजसैः प्राणैः प्राणः कर्मेन्द्रियैः सह प्राणैः इत्युक्तौ प्राणापानादि पञ्चवृत्तिभिः अनन्तरं कर्मेन्द्रियैः कर्मेन्द्रियाणि वागादीनि एतैः दशभिः सहितः योऽयं मुख्यः प्राणः स एव प्राणः इति वा प्राणमयकोशः इति वा उच्यते। राजसैः इति किमर्थम् उक्तं? पूर्वमुक्तं वर्तते रजोंशैः पञ्चभिस्तेषाम् इत्युक्तं। पञ्चतन्मात्रगत रजोंशेभ्यः एतानि जातानि। तत्र समष्ट्या प्राणः जातः, तत्तत् व्यष्ट्या अर्थात् तत्तत् भूतगत रजोंशेन तत्तत् कर्मेन्द्रियं जातम्। अग्रे सात्विकैर्धीन्द्रियैः साकं विमर्शात्मा मनोमयः। विमर्शात्मा विमर्शसंशयः संशयात्मकं पंचभूतसत्त्वकार्यं यन्मनः मनो विमर्शरूपं स्यात् बुद्धिः स्यात् निश्चयात्मका इति पूर्वमुक्तं। तत्र संशयात्मकवृत्तिवद् अन्तःकरणं तदेव मनः। पंचभूतसत्त्वकार्यं सत्त्वगुणस्य गुणानां कार्यम् उक्तं। तत् सात्विकैः प्रत्येकं भूतसत्त्वकार्यभूतैः धीन्द्रियैः ज्ञानेन्द्रियैः श्रोत्रादिभिः पंचभिः ज्ञानेन्द्रियैः साकं सहितं मनोमयः। ज्ञानेन्द्रियैः सहितं मनः मनोमयकोशः इत्युच्यते इति पूर्वेण सम्बन्धः। निश्चयात्मिका इत्यपि वर्तते। निश्चयात्मिका इति अग्रिमश्लोके निश्चयात्मिका धीः तेषामेव सत्त्वकार्यरूपा बुद्धिः तैरेव पूर्वोक्तैर्ज्ञानेन्द्रियैः साकं सहिता सती विज्ञानमयाख्यः कोशः स्यात्। तैरेव साकं विज्ञानमयो धीर्निश्चयात्मिका इति श्लोकारम्भं भवति। तेन किमुक्तम् इत्युक्तौ ज्ञानेन्द्रियैः सहितं विज्ञानं। विज्ञानं नाम करणव्युत्पत्त्या विज्ञायते अनेन इति व्युत्पत्त्या विज्ञानशब्दः अत्र कोशनिरूपणावसरे बुद्धिपरः। अग्रे कारणे सत्त्वमानन्दमयो मोदादिवृत्तिभिः इति वर्तते। कारणे इत्युक्तौ सा कारणशरीरं स्यात् इति पूर्वमुक्तम्। अविद्या कारणशरीरभूतायाम् अविद्यायां यन्मलिनसत्त्वं अस्ति तत् मोदादिवृत्तिभिः प्रियमोदप्रमोदाख्यैः इष्टदर्शनलाभभोगजन्यैः सुखविशेषैः सहितम् आनन्दमयाख्यः कोशः स्यात् इति। अन्तिमः आनन्दमयकोशः। आनन्दमयकोशो नाम कः इति चेत् प्रियमोदप्रमोदसंज्ञितैः प्रियमोदप्रमोदाख्यैः सुखविशेषैः अर्थात् अविद्या इति प्रागुक्ता मलिनसत्त्वप्रधान अविद्या इति। यद्यपि तत्र सत्त्वगुणस्तु वर्तते एव, सत्त्वगुणस्य कारणादेव प्रियं मोदः प्रमोदः इति तिस्रः वृत्तयः जायन्ते। एते सुखविशेषाः भवन्ति। व्याख्याने तत् लिखितं तदेव तैत्तरीयोपनिषदि तस्य प्रियमेव शिरः मोदो दक्षिणः पक्षः प्रमोद उत्तरः पक्षः इत्युक्तम्। तमेव अर्थम् अभिप्रेत्य अत्रापि व्याख्याने इष्टदर्शनलाभभोगजन्यैः इष्टवस्तुदर्शनेन यत् सुखं जायते तत् प्रियम् इत्युच्यते। अनन्तरं तदेव इष्टं वस्तु यदा लभ्यते तदा यः आनन्दः अथवा यत् सुखं तत् मोदः इत्युच्यते। अनन्तरं तस्य इष्टवस्तुनः भोगेन यः आनन्दः जायते सः आनन्दः प्रमोदः इत्युच्यते। यथा लोके बहवः दृष्टान्तः दातुं शक्यते। इदानीं भोजनकालः सन्निहितः वर्तते, तर्हि तत्र वितरणार्थं भोजनम् आयाति दृष्ट्वैव कश्चन आनन्दः भवति। यदा तत् भोजनपात्रम् अस्माकं हस्ते आगतं, स्थाली हस्ते वर्तते, इतोपि सुखम् आगतम्, अयं मोदः इत्युच्यते। यदा भोजनं कुर्मः तदा यत् सुखं जायते तदेव प्रमोदः इत्युच्यते। एवं सुखविशेषाः
एतैः सहितं अविद्यायां विद्यमानं सत्वं प्रियमोद प्रमोदाख्य सुखविशेषैः सहिता अविद्या अथवा तत्र अविद्यायां विद्यमानः सत्वगुणः तदेव आनन्दमयः इत्युच्यते। आनन्दः न तः आनन्दः अन्यः, अयं तु आनन्दमयः। आनन्दस्तु ब्रह्मणः स्वरूपं सुखविशेषः इति उच्यते। अत्र तु इदानीं विषयसंयोगजन्यमिदं सुखम्, अतः एतैः सुखविशेषैः सहिता अविद्या एव आनन्दमयकोशः इत्युच्यते। एवम् एते पञ्चकोशाः ननु स्थूलशरीरादीनाम् अन्नमयादिशब्दवाच्यत्वे स वा एष पुरुषः अन्नरसमयः इत्युपक्रम्य तस्माद्वा एतस्मादन्नरसमयादन्योन्तरात्मा प्राणमयः अन्योन्तरात्मा मनोमयः इत्यादिषु तत्त्वात् आत्मनः अन्नमयादिशब्दवाच्यत्वं कथम् उच्यते इत्याशङ्क्य मया पूर्वम् एतद् अग्रे वक्ष्यते इत्युक्तं। तदिदानीं ग्रन्थकारः व्याख्यानकारश्च वर्णयतः अन्नं प्राणः इत्येवम् उक्तम्। अस्य मूलं तैत्तरीयोपनिषत्। तैत्तरीयोपनिषदि कथम् अस्ति इति चेत् एवं तत्र आरम्भः स वा एष पुरुषः अन्नरसमयः, अन्नमयः अन्नरसमयः समानम् इत्युपक्रम्य अग्रे किमुक्तम् तस्माद्वा एतस्मादन्नरसमयात् अन्योन्तर आत्मा प्राणमयः इत्युक्तम्। आत्मा अन्नमयः, अग्रिमपर्याये आत्मा प्राणमयः, पुनः अग्रिमपर्याये मनोमयः, अनन्तरं विज्ञानमयः आनन्दमयः। कथम् अयम् आत्मा आनन्दमयो भवति अथवा विज्ञानमयो भवति प्राणमयो भवति इति चेत् तत्र कारणं दर्शयति देहादीनाम् अन्नादिविकारत्वेन अन्नमयादिशब्दवाच्यत्वम्। अत्र द्वेधा विभागः। इदं शरीरम् उद्दिश्य यदा अन्नमयम् इति शब्दः प्रयुज्यते तदानीम् अन्नविकारः इत्यर्थः। यतः तस्मादेव इदं शरीरम् उत्पन्नम्, अतः अन्नमयं शरीरम्, अन्नविकारः, अन्नस्य परिणामः इति यावत्। आत्मनस्तु तेन तेन कोशेन तादात्म्याभिमानात् इत्याह। आत्मा कथम् अन्नमयः अथवा प्राणमयः भवति इत्युक्तौ तेन कोशेन सह तादात्म्यम् अभिमन्यमानः अयम् आत्मा। तस्मात् कोशात्, अन्नमय कोशाद्वा अन्यस्माद्वा पार्थक्येन आत्मानं न जानाति, तेन तद्विशिष्टः भूत्वा तस्मात् विविक्ततया आत्मानम् अजानन् अयम् आत्मा अन्नमयो भवति। तदुक्तं मूले तत्तत्कोशैस्तु तादात्म्यात् आत्मा तत्तन्मयो भवेत्। अन्नमयकोशेन तादात्म्यम् अभिमन्यमानः आत्मापि अन्नमयः, एवं प्राणमयकोशे, एवं सर्वत्रापि कोशे इति इत्यर्थः। तुशब्दश्च आत्मनः इत्यर्थः। तुशब्दश्च आत्मनः कोशेभ्यो वैलक्षण्यद्योतनार्थः। तु इति वर्तते श्लोके। तत्तत्कोशैस्तु तुशब्देन किं क्रियते? वैलक्षण्यं। कथं वैलक्षण्यम् उच्यते इति चेत् एतेभ्यः कोशेभ्यः आत्मा विलक्षणः। कोशास्तु जडाः अनात्मभूताः, अयन्तु आत्मा चेतनः इति अनेकधा वैलक्षण्यम्। कथं तर्हि एवं विधस्य आत्मनः ब्रह्मत्वं भवति इत्याशङ्क्य तर्हि अयम् आत्मा इत्युक्तम्। इदानीम् अन्नमयः प्राणः मयः इत्यपि उक्तम्। कथम् अन्नमयादिरूपेण स्थितः अयं जीवः ब्रह्म स्यात् इति आशङ्क्य कोशेभ्यो विवेचनात् भवति इत्याह। यदा विवेकं न कुर्मः, विवेको न विवेचनं, यदा विवेचनं न कुर्मः तदा तु सर्वेषाम् एतेषां कोशानां धर्माः आत्मन्येव। तत्तत्कोशे स्थितापि धर्माः अध्यासाद् आत्मनि आगताः। तदानीं तु एतादृशकोश तद्धर्मविशिष्टः आत्मा जीवः ब्रह्म इति नोच्यते। किन्तु आरोपितानाम् एतेषां परित्यागे यच्चैतन्यमात्रम् अवशिष्यते तद्ब्रह्म इत्युच्यते।
अतः कोशेभ्यो विवेचनात् जीवः ब्रह्म भवति इत्याह अन्वयेति। अन्वय व्यतिरेकाभ्यां पंचकोश विवेकतः स्वात्मा स्वात्मानं तत उद्धृत्य परं ब्रह्म प्रपद्यते इति वर्तते। तत्र पंचानाम् अन्वय व्यतिरेकाभ्याम् अन्वय व्यतिरेको अग्रे वक्ष्यते। वक्ष्यमाणाभ्यां पंचकोश विवेकतः अन्वय व्यतिरेकाभ्याम् इदं ज्ञातव्यं वर्तते आत्मा पंचकोशेभ्यः भिन्नः। एवं यदा जानाति पंचकोशेभ्यः भेदेन यदा आत्मानं जानाति तदा आत्मा ब्रह्म, अयमात्मा ब्रह्म। पंचानां कोशानाम् अन्नमयादीनां विवेकतः प्रत्यगात्मनो विवेचनेन पृथक्करणेन इति एकः अर्थः। यद्वा पंचकोशेभ्यः अन्नमयादिभ्यः आत्मनः पृथक्करणेन उभयथापि व्याख्यानं कृतं। पंचानां कोशानाम् अन्नमयादीनां विवेकतः इत्युक्तौ प्रत्यगात्मनः विवेचनेन पंचकोशेभ्यः आत्मा भिन्नः अथवा आत्मापेक्षया पंचकोशाः भिन्नाः। घटो न पटः, पटो न घटः, उभयथा भेदः वर्तते। तद्वत् उभयथापि अत्र व्याख्यानं कृतं। पंचकोशेभ्यः अन्नमयादिभ्यः आत्मनः पृथक्करणेन स्वात्मानं प्रत्यगात्मानं तत उद्धृत्य ततः तेभ्यः कोशेभ्यः उद्धृत्य बुद्ध्या निष्कृष्य। उद्धृत्य इत्युक्तौ तत्र नदी प्रवाहे पतितस्य कीटस्य उद्धरणं यथा तथा न, किन्तु बुद्ध्या निष्कृष्य बुद्ध्या इदं निर्धारणीयम्, एवं निष्कर्षः कर्तव्यः एते तु अनात्मभूता एव नैव आत्मानः इति निष्कृष्य इत्यस्मिन् बुद्ध्या निष्कृष्य इत्यस्मिन् अर्थे उद्धृत्य चिदानन्दस्वरूपं निश्चित्य। एतेषां पृथक्करणे सति किं वर्तते? चिदानन्दस्वरूपं ब्रह्म। तदेव यत् चिदानन्दस्वरूपं सत्त्वं तु प्रागेव जानाति, सच्चित् आनन्दस्वरूपं ब्रह्मैवाहमस्मि इति निश्चित्य परं ब्रह्म ब्रह्म वेद ब्रह्मैव भवति इति मुण्डकश्रुतिः। यः ब्रह्म जानाति सः स्वयं ब्रह्मैव भवति। अतः परं ब्रह्म पूर्वोक्तलक्षणं प्रपद्यते प्राप्नोति। ब्रह्म ज्ञात्वा जीवः ब्रह्मैव भवति इत्यर्थः। अभाने स्थूलदेहस्य स्वप्ने यद्भानमात्मनः सोऽन्वयः तद्भाने अन्यानवभासनम् अन्वय व्यतिरेकौ इत्युक्तम्। तौ इदानीं प्रदर्श्येते। विवक्षितौ अन्वय व्यतिरेकौ दर्शयति अभाने इति। अभाने स्थूलदेहस्य इति वर्तते। अभान इति स्वप्नावस्थायां स्थूलदेहस्य अन्नमयकोशस्य अभाने एवं वर्तते। एते पंचकोशाः अथवा इमानि त्रीणि शरीराणि क्रमेण एकैकस्याम् अवस्थायां व्यवहारविषयाः भवन्ति। यथा सुषुप्तौ केवलं आनन्दमयकोशः अथवा कारणशरीरं, स्वप्ने सूक्ष्म शरीरम् अर्थात् प्राणमय मनोमय विज्ञानमय कोशाः, जागृत अवस्थायां स्थूल शरीरम् अथवा अन्नमय कोशः इति पंचकोशाः अथवा त्रीणि शरीराणि, किन्तु सर्वत्रापि आत्मा एक एव। आदितः आरभ्य इदं निरूपितम्। एक एव आत्मा तत्तदुपाधिकः सन् तत्तन्नाम भाग् भवति। वस्तुगत्या सः तेभ्यो भिन्नः। इदं कथं वयं शास्त्रेण यद्यपि उपदिश्यते युक्त्या ज्ञातुं शक्नुमो वा?
आत्मा स्थूलशरीरात् भिन्नः सूक्ष्मशरीरात् भिन्नः इत्येवं ज्ञातुं शक्यते वा युक्त्या इति विचार्यमाणे शक्यते इति वदति ग्रन्थकारः। यथा स्वप्ने स्वप्नावस्थायां किं भवति तत्र स्थूलदेहो न भवति। एवं प्रथमतः उच्यते यदिदं स्थूलशरीरम् अहं स्थूलः इति जागृद्दशायां जीवस्य व्यवहारहेतुः, एवं विधः व्यवहारः स्वप्ने नास्ति। आत्मा वर्तते न वा? आत्मा तु अस्ति। यदि आत्मनि स्वत एव इदं स्थूलत्वं स्यात् अथवा स्वत एव स्थूलदेहवान् स्यात् आत्मा, तर्हि स्वप्नकालेपि तत् स्थूलत्वं वा स्थूलदेहो वा अनुवर्तेत। स्वप्नकाले तु तथा न भवति। स्वप्नकाले तु सूक्ष्मशरीरप्रयुक्तः व्यवहारः भवति, न तु स्थूलशरीरप्रयुक्तः। अत एव स्वप्नं पश्यन्तं पुरुषं भवन्तः ताडयन्तु, तस्य प्रबोधो न भवति, सः न जानाति। कदाचित् तस्य हस्ते वा कण्ठे वा विद्यमानं सुवर्णं स्वीकृत्य अन्यः गच्छति, सः न जानाति। एवञ्च स्थूलशरीरप्रयुक्तः व्यवहारः जाग्रदवस्थायां भवति, तत् स्वप्ने। स्वप्ने आत्मा तु वर्तते, किन्तु स्थूलशरीरप्रयुक्तः व्यवहारः नास्ति। तेन किं ज्ञातुं शक्यते? मया कश्चन दृष्टान्तः पूर्वम् उक्तः। जले गन्धः अनुभूतः अथवा कदाचित् जले रूपमपि दृश्यते, वृष्टिकाले विशिष्य। तर्हि इदं रूपं वस्तुगत्या जले नास्ति इति कथं ज्ञातुं शक्यते इति चेत्, कदाचित् शुद्धं जलं यदा भवति तत्तु जलमेव, तत्र जलं तु अस्ति, प्राग् दृष्टं रूपं नास्ति। तेन वयम् अनुमातुं शक्नुमः वस्तुगत्या अस्मिन् जले इदं रूपं नास्ति। यदि वस्तुतः एव तद्रूपं जले स्यात् तर्हि इदानीं जलस्य सत्त्वे तद्रूपमपि स्यादेव, रूपं तु नास्ति। एतदेव अन्यत्र भवतीकारैः उच्यते, येषु यावर्तमानेषु यदनुवर्तते तत्तेभ्यो भिन्नं यथा कुसुमेभ्यः सूत्रम् इत्युच्यते। अस्यार्थः एकां मालां भवन्तः पश्यन्तु, तत्र सर्वत्रापि एकं सूत्रम् अनुगतम्, अनेकानि पुष्पाणि भवन्ति। यत्र एकं पुष्पं वर्तते तत्र द्वितीयं नास्ति। एवं चिन्तयन्तु भवन्तः, तस्यां मालायां 25 पुष्पाणि सन्ति। यत्र प्रथमं पुष्पं वर्तते तत्र द्वितीयं नास्ति, यत्र द्वितीयं तत्र प्रथमं नास्ति, न वा तृतीयम्। एवं तत्तत्स्थानेषु पुष्पाणि भिद्यन्ते, किन्तु सर्वत्रापि एकमेव सूत्रम् अनुगतम्। यदि तत् सूत्रं पुष्पेभ्यः भिन्नं न स्यात् तर्हि किं स्यात्? पुष्पाणां व्यावृत्तौ सूत्रमपि न स्यात्। सूत्रं तु अनुवर्तते, पुष्पं यद्वा भवतु सूत्रं तु सर्वत्र समानम्। तेन अवश्यम् इदं ज्ञायते यत् तेभ्यः पुष्पेभ्यः इदं सूत्रं भिन्नम्। येषु यावर्तमानेषु, येषु पुष्पेषु यावर्तमानेषु यदनुवर्तते, सूत्रम् अनुवर्तते, तत् सूत्रं तेभ्यः भिन्नं, पुष्पेभ्यः भिन्नम् इति। अत्रापि स एव न्यायः उपयुज्यते। अस्तु, अद्य अत्र स्थापयामः, श्वः अनुवर्तयामः। अस्तु महोदय, अस्तु अस्तु, नमांसि महोदय। अस्तु। अखण्डं सच्चिदानन्दम् अवाङ्मनसगोचरम् आत्मानमखिलाधारम् आश्रये भीष्टसिद्धये। अस्तु। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूप